Namaste Hari Om. Welcome to Shavadi channel. We are continuing with our Soundera Lahari chanting and memorization series. As always please begin the recitation with the Dhyana shloka, lauhithya nirjita japa which is also part of this uh, series and the lyrics of the Dhyana shloka are also given in the description box for ease of learning and chanting. In this video we will be learning लहरी श्लोक नंबर ट्वेंटी नईन एंड थर्टी ईच श्लोक इज रिपीटेड थ्राइस इन ऑर्डर टू फेसिलेटेट दिंग श्लोकाजर पुरा क स्खलसि जहिजम्भानि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते किरीटं वैरिञ्चं परिहर पुरः कैटभृदः कठोरे कोटिरे रे स्खलसि भानि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते विजयते। वैरिञ्चम् परिहर पुरः कैटभिदः कठोरे कोटीरे स्खलसि जहि जम्भानि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूता घृणिभिरणिमात्या भिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीरा जनविधिम् स्वदेहोद्भूताभिर्घृणिभिरणिमात्या भिरभितः निक्षेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् स्वदेहोद्भूताभिर्घृणिभिरणिमात्या भिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्याः त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः नी विरचयति नीरा जनविधिम्